वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां सर्वेभ्यः भवद्भ्यः हार्दं स्वागतं समर्पयामः। मम नाम जय रामकृष्णः इति तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरण विभागे आचार्योऽस्मि। सम्प्रति लघुशब्देन्दुशेखरे स्त्रीप्रत्यय प्रकरणम् अवीभाव प्रकरणं च समाश्रित्य यत् दशमं पत्रं प्रवर्तते तत्र पाककर्ण इत्यादि सूत्रचतुष्टय विचारः अद्यतन पाठे भविष्यति। अस्य पाठस्य मुख्याः अंशाः सन्ति यथा प्रस्तावना, उपोद्घातः, पाककर्ण इत्यादि सूत्रार्थविचारः, इतो मनुष्यजातेः इति सूत्रार्थविचारः, ऊमुतः इति सूत्रार्थविचारः, पंगोश्च इति सूत्रार्थविचारः इत्येवं सूत्रचतुष्टयस्य विचारात् परम् एतेषां सर्वेषां सूत्राणां यः सारः अस्ति स तु पाठस्य सारः इत्यंशे निरूपयिष्यते। अतीते पाठे गोत्रञ्च चरणैः सह इति जातिलक्षणे चरणवाचक उदाहरण प्रक्रिया प्रदर्शिता। कथं कठी इत्यत्र कथं भवति, बह्वृचि इत्यत्र कथं भवति इति चरणवाचक उदाहरण प्रक्रिया तत्र प्रदर्शिता। ततः स्त्रियाः अध्ययनाभावेपि तद्वंश्यत्वात् ताच्छब्द्यम् इति, नाम कठी बह्वृचि इत्येवं रीत्या उदाहरणानि भवद्भिर्दीयन्ते, किन्तु तत्र स्त्रियाः वेदाध्ययन अधिकारः नास्ति किल, तर्हि कथम् इदम् उदाहरणं गोत्रञ्चरणस्य इत्यस्य वक्तुं शक्यते इति चेत् तद् यद्यपि तस्याः अध्ययन अधिकारः नास्ति चेदपि तद्वंश्यत्वात् ताच्छब्द्यम् इति विचारः जातः। ततः आकृतिग्रहण इति एकमेव लक्षणम् इत्यत्र भाष्यप्रामाण्यं प्रदर्शितं। तदनु प्रादुर्भाव विनाशाभ्याम् इत्यादि जातेः लक्षणान्तरं प्रदर्शितं, किन्तु तत् लक्षणं कैयटेन नाभ्युपगतं, नागेशस्तु तत् लक्षणं स्वीकरोति। अत एव नाम प्रादुर्भाव विनाशाभ्याम् इत्यादि जातिलक्षणस्य स्वीकारादेव युवशब्दादौ जातिकार्यविकल्पः, कदाचित् जाति निमित्तकं कार्यं प्रवर्तते, कदाचित् नास्ति। कुतः इत्युक्ते ऋषिद्वयोक्तप्रामाण्येन कदाचित् जातित्वं वर्तते, कदाचित् जातित्वं नास्ति इति। तत्र तत्तल्लक्ष्यानुसारेण क्वचित् जातिः स्वीक्रियते, क्वचित् न इति। एवं जातेरस्त्रीविषयादयोपधात् इति सूत्रे अस्त्रीविषयात् इति शब्दार्थस्य विचारः कृतः। जातिरूपप्रवृत्तिनमयित्त ऐक्ये ङीष्प्रत्ययः भवति इति निरूपितम्। एवमाद्याः अंशाः अतीते पाठे महता विस्तरेण चर्चिताः। सम्प्रति अस्मिन् पाठे नित्यस्त्रीत्वेपि ङीष्प्रत्ययसिद्ध्यार्थः पाककर्ण इति सूत्रारम्भः इति निरूपयिष्यते। इतो नाम वस्तुतः जातेरस्त्रीविषयादयोपधात् इति सूत्रेण ङीष् उक्तः। स च ङीष् कुत्र भवति? अस्त्रीविषये, नाम यः शब्दः नित्यस्त्रीलिङ्गो न भवति तत्रैव। नित्यस्त्रीलिङ्गेऽपि ङीष्प्रत्ययः यत्र इष्टः क्वचित् तदर्थं पाककर्ण इत्यादि सूत्रम् आरब्धम् इति तद्विचारः करिष्यते। ततः इतो मनुष्यजातेः इति सूत्रार्थविचार अवसरे प्रसङ्गात् तित्तिरि इति शब्दस्य स्त्रियां प्रयोगः वर्तते इत्यत्र प्रामाण्यं प्रदर्शयिष्यते। ततः पश्चात् ऊमुतः इति सूत्रे ङकार दीर्घोच्चारणयोः, नाम ऊङ इत्यत्र ङकारस्य किं प्रयोजनम्, एवं ऊ इत्यत्र दीर्घोच्चारणम् अनावश्यकं, ह्रस्वेनैव सिद्ध्यति किल इत्येवं रीत्या तत्र प्रश्नः समाधानं च। अनया रीत्या ऊमुतः इति सूत्रे
नकारोच्चारणस्य दीर्घोच्चारणस्य च प्रयोजनं विचारयिष्यते। ततः पंगोश्च इति सूत्रव्याख्यावसरे श्वशुरस्योकारकारलोपश्च इति वार्तिकार्थः निरूपयिष्यते। वस्तुतः श्वशुरश्वश्रा इति निर्देशेनैव श्वश्रूशब्दः सिद्ध्यति इति हेतोः श्वशुरस्योकारकारलोपश्च इति वार्तिकमनावश्यकम् इति निरूपयिष्यते। एवमाद्याः अंशाः अस्मिन् पाठे विस्तरेण विचारयिष्यन्ते। तत्रादौ पाककर्ण इत्यादि सूत्रस्य लघु व्याख्यानं क्रियते। पाककर्ण पर्ण पुष्प फल मूल वालोत्तर पदाच्च इति सूत्रम्। अष्टाध्याय्यां चतुर्थाध्यायस्य प्रथमे पादे चतुष्षष्टितमं सूत्रमिदम्। अत्र ञाप्रातिपदिकात् स्त्रियाम् अनुपसर्जनात् इति अधिकारत्रयम् उपतिष्ठते। एवं अन्यतो ङीष् इति सूत्रात् ङीष् इति पदम् अनुवर्तते। जातेरस्त्री विषयादयोपधात् इति सूत्रात् जातेः इति पदम् अनुवर्तते। पाककर्ण पर्ण पुष्प फल मूल वालोत्तरपदाच्च इत्यत्र समाहारद्वन्द्वगर्भित बहुव्रीहिः। कथम् इत्युक्ते पाकश्च कर्णश्च पर्णञ्च पुष्पञ्च फलञ्च मूलञ्च वालश्च एतेषां समाहारः पाककर्ण पर्ण पुष्प फल मूल वालम् इति द्वन्द्वसमासः, समाहारद्वन्द्वः। तदनन्तरं पाककर्ण पर्ण पुष्प फल मूल वालम् उत्तरपदं यस्मिन् तत् इत्यर्थे अनेकमन्यपदार्थ इति सूत्रेण बहुव्रीहिः समासः। अनया रीत्या अत्र पाककर्ण पर्ण पुष्प फल मूल वालोत्तरपदात् इति पदे समाहारद्वन्द्वगर्भित बहुव्रीहिः समासः। अनेन सूत्रेण किं विधीयते? ङीष् प्रत्ययः विधीयते। ङीष् प्रत्यय विधानं तु जातेरस्त्री विषयादयोपधान सूत्रेणैव सिद्ध्यति किल इति चेत् सत्यम्। अस्त्री विषयात् नाम यः शब्दः नित्यस्त्रीलिङ्गः न भवति तत्रैतत् सूत्रं प्रवर्तते। इदानीं ये च शब्दाः पाककर्ण इत्यादौ नित्यस्त्रीलिङ्गः भवन्ति तत्रापि ङीष् प्रत्यय सिद्ध्यर्थम् अस्य सूत्रस्य आरम्भः। तथा च पाकाद्युत्तरपदात् नाम यस्मिन् प्रातिपदिके उत्तरपदं पाक कर्ण पर्ण पुष्प फल मूल वाल इत्येतेषु अन्यतमं भवति चेत् नाम पाकाद्युत्तरपदात् जातिवाचिनः समुदायः जातिवाचकः भवति चेत् स्त्रीविषयादपि ङीष् प्रत्ययः स्यात् इति सूत्रार्थः। क्रमेण उदाहरणानि पश्यामः। ओदनपाक इति प्रातिपदिकं, पाकान्तं प्रातिपदिकमिदम्। एवं शङ्कुकर्ण कर्णान्तं, शालपर्ण पर्णान्तं, शङ्खपुष्प पुष्पान्तं, दासीफल फलान्तं, दर्भमूल मूलान्तं, गोवाल वालान्तम्। अतः एतेषु उदाहरणेषु सर्वत्रापि पूर्वोक्तया रीत्या पाककरणादयः शब्दाः अन्ते सन्ति। अयं समुदायः जातिवाचकश्च भवति इति हेतोः प्रकृतसूत्रेण नाम एते शब्दाः नित्यस्त्रीलिङ्गाश्च। अत एव अनेन सूत्रेण ङीष् प्रत्ययविधानम्। एते च शब्दाः ओषधिविशेषे रूढाः न तु ओदनपाकी इत्युक्ते ओदनं पचति इति ओदनपाकी शङ्कुकर्णीशा इत्यत्र व्युत्पत्त्यर्थः नैव प्रदर्शनीयः, ओषधिविशेषे रूढाः एते इति। सम्प्रति लघुशब्देन्द्रशेखररीत्या विचारः। पाककर्ण जातिवाचिनः किं बहुपुष्पा शाखा स्त्रीविषयादपीति अजात्यर्थं तु न
प्राक् पुष्पादिषु जातिवचनेषु नित्यस्त्रीलिङ्गेषु सदच्काण्ड इत्यादि निषेधात् योपधादपीति पुनर्जातिग्रहणादिति भावः अस्त्री विषयादितु पूर्वसूत्रेण विच्छिन्नम् इति लघुशब्देन्दुशेखरे नागेशोपाध्यायस्य पंक्तयः सम्प्रति एतासां पंक्तीनाम् अर्थः विवरीष्यते। एतेषाम् अर्थः सुस्पष्टः वर्तते। कथं? जातिवाचिनः किं बहुपुष्पा शाखा इति। पुष्पशब्दः अत्र अन्ते वर्तते, किन्तु बहुपुष्प इति शब्दः जातिवाचकः नास्ति इति हेतोः अस्य सूत्रस्य अप्रवृत्त्या अत्र ङीष् न भवति, किन्तु टबेव। बहुपुष्पा शाखा नाम बहूनि पुष्पाणि यस्यां शाखायां सा शाखा बहुपुष्पा इत्युक्ते अत्र जातिवाचकत्वम् अस्मिन् नास्ति इति हेतोः ङीष् न भवति। एवं स्थिते स्त्री विषयादपि इति पूर्वसूत्रम् अस्त्री विषयेव, स्त्री विषयादपि ङीष् प्रत्यय सिद्ध्यर्थमिदं सूत्रम् इत्युक्तम्। तावदेव एतत् सूत्र प्रयोजनं। नाम स्त्रीलिंग विषयेपि नित्यस्त्रीलिंग विषयेपि ङीष् प्रत्यय सिद्धिः अस्य प्रयोजनम्। अजात्यर्थं तु न, नाम जाति भिन्नत्वेपि इदं सूत्रं प्रवर्तते इति तु नास्ति इत्यर्थः। प्राक् पुष्पादिषु नाम पूर्वम् अजाद्यदष्टापित्यत्र इदं वार्तिकमेकमागतं सदच्काण्ड प्रादशदेकेभ्यः पुष्पात् इति। प्राक् पुष्पा, प्रत्यक् पुष्पा, सत्पुष्पा इत्यादि। प्राक् पुष्पादिषु जातिवाचकेषु शब्देषु नित्यस्त्रीलिङ्गेषु ते शब्दाः नित्यस्त्रीलिङ्गाः जातिवाचकाश्च। तत्रापि वस्तुतः प्रकृतसूत्रेण ङीष् प्रत्ययः प्राप्नोति, किन्तु एनं ङीष् प्रत्ययं बाधित्वा सदच्काण्ड प्रादशदेकेभ्यः पुष्पात् इति वार्तिकेन तत्र टाप् प्रत्ययः विधीयते इत्यंशः तद्वार्तिकव्याख्यावसरेपि पूर्वं प्रतिपादितः वर्तते। एवं स्थिते योपधादपि इति पुनः जातिग्रहणादिति भावः। नाम यस्तु योपदः भवति, यकारोपदः भवति, तत्रापि इदं प्रवर्तते। कुतः इत्युक्ते पुनः जातिग्रहण सामर्थ्यात् इति अर्थः। अस्त्री विषयादिति तु पूर्वसूत्रेण विच्छिन्नम्। अस्मिन् सूत्रे अस्त्री विषयादि पदं नानुवर्तते इति भावः। तदनन्तरम् इतो मनुष्यजातेः इति द्वितीयं सूत्रम् अस्य सूत्रस्य लघुव्याख्यानं क्रियते। अष्टाध्याय्यां चतुर्थाध्यायस्य प्रथमे पादे पंचषष्टितमं सूत्रमिदम् इतो मनुष्यजातेः इति। इतः मनुष्यजातेः इति पदविभागः द्विपदं सूत्रमिदम्। अत्रापि ज्ञाप्रातिपदिकात् स्त्रियाम् अनुपसर्जनात् इति त्रीणि अधिकारसूत्राणि प्रवर्तन्ते। अन्यतो ङीष् इति सूत्रात् ङीष् इति पदम् अनुवर्तते। तथा च इतः नाम प्रातिपदिकादित्यनुवर्तते इत्युक्तं तस्य विशेषणम् इतः इति। तेन येन विधस्तदन्तस्य इति सूत्रानुसारेण तदन्तविधः लभ्यते। तथा च इदन्तात् नाम ह्रस्वैकारान्तात् मनुष्यजातिवाचकात् स्त्रियां ङीष् प्रत्ययः भवति इति सूत्रार्थः। यथा दाक्षी इति दक्ष इति प्रातिपदिकं तत्र अपत्यार्थे अत इति सूत्रेण ई प्रत्ययः प्रवर्तते। तद्धिते श्वजामादि इति सूत्रेण आदिवृद्धिः दाक्ष इति सम्पन्नं यस्य इति सूत्रेण अकारस्य लोपे दाक्ष इ दाक्षि। इदानीं दाक्षि इति शब्दः इकारान्तः वर्तते। गोत्रञ्च चरणैः सह इति गोत्रापत्य प्रत्ययान्तत्वेन जातित्वमप्यस्ति इति हेतोः सा च जातिः मानुषजातिः। अतः दाक्षि इति शब्दः मानुषजातिवाचकः इकारान्तश्च इति हेतोः अनेन सूत्रेण ङीष् प्रत्यये कुरुते सति दाक्षि ई यस्य इति च इकारस्य लोपे दाक्षी इति।
गोत्रञ्च चरणैः सह इति पूर्वं पठितमस्माभिः, तेन जातित्वं वर्तते इति। अतः दाक्षीति तत्र इयन्तात् अनेन सूत्रेण ङीष् प्रत्ययः सिद्ध्यते। एवं स्थिते जातेरस्त्रीविषयादयोपधात् इति सूत्रेण अत्र सिद्ध्यति किल इत्युक्ते सत्यं, किन्तु यकारोपधत्वेपि ङीषर्थमिदं, यतो हि तत्र तु अस्त्रि अयोपधात् इत्युक्तं, नाम यत्र योपधं यकारोपधं प्रादिकं तत्र तु न भवति इति। अत्र तु योपधत्वेव ङीष् विधानाय इदं सूत्रं। यथा उदमेय इति कश्चन पुरुषः, उदमेयस्य अपत्यं स्त्री इत्यस्मिन् अर्थे पूर्वोक्तया रीत्या अत सूत्रेण ई प्रत्ययः क्रियते, आदिवृद्धौ औदमेय पूर्वसूत्रेण साधयितुं शक्यते, किन्तु यकारः अत्र उपधा अस्ति इति हेतोः अत्र पूर्वसूत्रेण न सिद्ध्यति, अतः अनेन सूत्रेण ई प्रत्ययः ङीष् क्रियते, पूर्वोक्तरीत्या यस्य चकारः औदमेयी। एवं स्थिते इदं सूत्रं कुत्र प्रवर्तते इत्युक्ते भगवता पाणिना स्पष्टमुक्तं मनुष्यजातिवाचकात् इति। तेन पक्षिजातिवाचकः यः शब्दः वर्तते, यथा तित्तिरि इति शब्दः, अयं यद्यपि इकारान्तः अस्ति, जातिवाचकोऽप्यस्ति, किन्तु मनुष्यजातिवाचकः नास्ति, पक्षिजातिवाचकः इति हेतोः अत्र तु ङीष् प्रत्ययः न भवति इति। अत्र शेखरकाराः तित्तिरिति स्त्री पुंसयोरपत्यान्ता द्विचतुष्षट्पदोरगाः इत्यमरात् अयं स्त्रियामपि इति भावः। इतः किं दरत् द्व्यै मगध इत्यणः अतश्च इति लुक् इति शेखरकाराणां पङ्क्तयः। इदानीं विवरणं दीयते। अत्र कश्चन प्रश्नः अस्ति, तित्तिरिः कुक्कुभो लावो जीवन् जीवंश्चकोरकः इति कोशः। एतत् कोशानुसारेण तित्तिरि इति शब्दः पुंलिङ्गे एव अस्ति। तर्हि स्त्रीलिङ्गे अस्य प्रयोगः नास्ति इति हेतोः स्त्रिया ङीष् प्रत्ययः भवति इति कथं वक्तुं शक्यते इति प्रश्नः। समाधानोच्यते, सत्यं भोः, भवदुक्तकोशानुसारेण अयं शब्दः पुंलिङ्गे एव अस्ति, स्त्रियां नास्ति, किन्तु अत्र कोशान्तरवचनप्रामाण्येन अमरकोशवचनप्रामाण्येन एवम् उच्यते, स्त्री पुंसयोरपत्यान्ता द्विचतुष्षट्पदोरगाः इति अमरकोशः। नाम अपत्यप्रत्ययान्ताः शब्दाः ये सन्ति ते स्त्रीपुंसयोः स्त्रियां पुंसि च भवन्ति इति। तदनन्तरं द्विचतुष्षट्पदोरगाः इत्युक्तं, नाम द्विपदाः, चतुष्पदाः, षट्पदा इति। एवं सर्पवाचनस्ते शब्दाः सन्ति, नाम द्विपद पक्षिविशेष, चतुष्पद एवं तत्र जन्तुविशेष मृगविशेषः, षट्पदाश्च ये सन्ति एवं षट्पद उरग सर्पवाचनस्य ये सन्ति एतेपि स्त्रियां पुंसि च भवन्ति इति। सम्प्रति तित्तिरीति पक्षिविशेषः अयञ्च द्विपदवाचकः भवति इति हेतोः अत्र स्त्रियां सम्भवोऽस्ति एतत् कोशवचनप्रामाण्येन, अतः अत्र ङीष् प्रत्ययः सिद्ध्यत्येव। एवं स्थिते इतो मनुष्यजातिः इत्यत्र इतः इत्युक्तं, तेन दरद् इति कश्चन दकारान्तोऽयं शब्दः, तस्मात् द्व्यच्कश्च अयं शब्दः दरद् द्व्यच्कः द्व्यै मगध कलिंग सूरमसादण इति सूत्रेण अण् प्रत्ययः अत्र क्रियते। दरद् अ ते तद्राजाः इति सूत्रेण अण् प्रत्ययस्य तद्राजसंज्ञा, तेन अतश्च इति सूत्रेण तस्य अणः लुक् भवति। इदानीं
दरद् इति शब्दः वस्तुतः मनुष्यजातिवाचकः एव, किन्तु इकारान्तत्वम् अस्मिन् नास्ति इति हेतोः अत्र ङीष् प्रत्ययः न प्रवर्तते। अतः इतः किं दरद् इति तत्र प्रत्युदाहरणं दत्तं। तदनन्तरं तृतीयं सूत्रम् ऊङुतः, तस्य आदौ लघुव्याख्यानं क्रियते। अष्टाध्याय्यां चतुर्थाध्यायस्य प्रथमे पादे षट्षष्टितमं सूत्रमिदम् ऊङुतः। ऊङ उतः द्विपदं सूत्रमिदं। ञाप्रातिपदिकात् स्त्रियाम् अनुपसर्जनात् इति सूत्रत्रयम् अधिक्रियते। एवं जातेरस्त्रीविषयादयोपधात् इति सूत्रात् जातेः इति पदम् अयोपधात् इति च पदम् अनुवर्तते। एवं मनुष्यजातेः इति सूत्रम् अनुवर्तते। प्रातिपदिकस्य विशेषणम् उतः इति, तेन येन विधिस्तदन्तस्य सूत्रानुसरणे तदन्तविधिर्भवति। तथा च एवमत्र सूत्रार्थः उदन्तात् अयोपधात् मनुष्यजातिवाचकात् ऊङ् प्रत्ययः स्यात् स्त्रियाम् इति। यथा कुरुः, कुरु इति प्रातिपदिकम्, उकारान्तं प्रातिपदिकमिदम्। यकारोपधत्वम् अत्र नास्ति, मनुष्यजातिवाचकश्च अयं कुरु इति। अतः अस्मात् ऊङ् प्रत्ययः क्रियते। ऊङ् इत्यत्र ङकारस्य अनुबन्धलोपे कुरु ऊ सवर्णदीर्घे कुरुः। अत्र कुरुनादिभ्यो ण्यः इति सूत्रेण कुरुशब्दात् ण्य इति प्रत्ययः। ते तद्राजाः इति सूत्रेण तस्य ण्य प्रत्ययस्य तद्राजसंज्ञा। स्त्रियाम् अवन्ति कुन्ति कुरुभ्यश्च इति सूत्रेण तस्य ण्य प्रत्ययस्य लुक्। एतावती प्रक्रिया तत्र कर्तव्या। स्थूलतः अस्माभिः उक्तं कुरुशब्दः ऊङ् प्रत्ययः सवर्णदीर्घः, किन्तु अत्र मनुष्यजातिवाचकत्वम् इत्यादि अपेक्षितं किल, तत् कथम् इत्युक्ते एतावती प्रक्रिया वर्तते। कुरुशब्दात् कुरुणादिभ्यो ण्यः इति सूत्रेण ण्य प्रत्ययः, ते तद्राजाः इति सूत्रेण तस्य ण्य प्रत्ययस्य तद्राजसंज्ञा। स्त्रियाम् अवन्ति कुन्ति कुरुभ्यश्च इति सूत्रेण तद्राज प्रत्ययस्य ण्य इत्यस्य लुक् भवति, तेन ऊकारः सम्प्रति क्रियते। पूर्वोक्तया रीत्या अपत्यप्रत्ययान्तत्वात् स्त्रीलिङ्गे वर्तते गोत्रञ्चरणैः सह। ऊङि सवर्णदीर्घे च कुरुः इति भवति। एवं स्थिते अयोपधादेव अयम् ऊङ् प्रत्ययः इत्युक्तं। तेन अध्वर्यु इति प्रातिपदिकम्, उकारान्तं प्रातिपदिकमिदं, मनुष्यजातिवाचकञ्च। अध्वर्यु इत्युक्ते यजुर्वेदसम्बन्धी पुरोहितः यः भवति, अध्वर्योद्गातृहोतरयजुस्सामर्ग्विदः क्रमात् इति कोशः। अतः अयं मनुष्यजातिवाचकः अस्ति, उकारान्तश्च अस्ति, जातिवाचकश्च, किन्तु यकारः उपधा अस्ति। अध्वर्यु उकारान्तः इत्युक्ते अलोन्त्यात् पूर्वसूत्रानुसरणे यकारोपधा अस्ति इति हेतोः अत्र तु ऊङ् प्रत्ययः न भवति इति। अत्र एकं वार्तिकम् अप्राणिजातेश्चारज्वादीनाम् उपसङ्ख्यानम् इति। नाम प्राणिजातिवाचकत्वाभावेपि ऊङ् प्रत्ययः भवति, किन्तु अरज्वादीनां, रज्वादि पर्युदासः, नाम रज्वादिभिन्नाः ये शब्दाः अप्राणिजातिवाचकाः तत्रापि भवति इति। अत्र अरज्वादि ह्रस्वान्त पर्युदासेन अलाबू कर्कन्धू इत्यत्र ऊङ् भवत्येव इति। अरज्वादीनाम् इत्युक्तम्। अत्र अंशद्वयं वर्तते। रज्वादिषु न भवति स्पष्टं। रज्जु इत्यत्र ह्रस्व उकारान्तः वर्तते। अनेन किं ज्ञायते, ह्रस्व उकारान्ताः ये रज्वादयः भवन्ति तत्र न इति। तेन अलाबू कर्कन्धो इत्यत्र ह्रस्वान्तत्वं नास्ति इति हेतोः निषेधाभावेन अत्र ऊङ् प्रत्ययः भवत्येव। अत एव नोङ् धात्वोः इति
निषेधः सिद्ध्यति नाम ऊङ् प्रत्ययः यत्र एवं धातुसम्बन्धीयः उकारः तत्र च अनयोः सूत्रार्थः एवं भवति तत् सूत्रार्थः अनयोः यणः परे शसादयः उदात्ताः न यथा अलाब्वा कर्कन्ध्वा इति इदानीम् अलाबू इत्यस्मात् तृतीया एकवचने यदा टा इति प्रत्ययः कृतः इकोणसूत्रणादेशे कृते सति अनयोः यणः परे अनयोः इत्युक्ते ऊङ् तथा धातु अनयोः इदानीम् अलाब्वा इत्यत्र ऊङ् प्रत्ययस्य ऊकारस्य स्तन्यणादेशः आगतः ततः परः यः शसादिः प्रत्ययः तत्र उदात्त निषेधः कृतः यथा अलाब्वा कर्कन्ध्वा इति अत्र शेखरकाराः ङकारः नाम ऊङ् इत्यत्र ङकारस्य का आवश्यकता ङकारः मास्तु ऊ उतः इत्येव भवति इत्युक्ते नोङ् धात्वोः इति विशेषणार्थः अन्यथा यवाग्वा इत्यादावपि निषेधः स्यात् दीर्घोच्चारणं प्रश्लेषेण उकारद्वय विधानद्वारा ब्रह्मबन्धोरित्यादि बहोरेहौ परकनिवृत्त्यर्थं रूपाणां सवर्णदीर्घेण सिद्धिरिति भाष्ये स्पष्टं श्वश्रूरिति तु श्वशुरश्वश्रवा इति निर्देशात् सिद्धं कुरूरिति एकादेशस्य पूर्वान्तत्वात् स्वादयः अध्वर्युरिति अध्वर्युशाखाध्यायवंशोद्भवा इत्यर्थः रज्वादि इति उत इति तु नेह संबध्यते अलाबोरिति भाष्योदाहरणादिति भावः कृकवाकुरित्यत्र मनुष्यजातिवाचित्वाभावात् पूर्वेणापि न इति शेखरे पङ्क्तयः अयमाशयः नकार अनुच्चारणेपि नम ऊङ्तः इति सूत्रेण विधीयमानः यः ऊङ् प्रत्ययः तत्र ऊङ् इत्यत्र ङकारस्य अभावेपि ऊ इत्येतावता उच्चारितेपि कुरुः इत्यादिकं रूपं सिद्ध्यत्येव एवं सिद्धे सति ङकारोच्चारणं किमर्थम् इत्युक्ते पूर्वमुक्तं नोङ् धात्वोः इत्यर्थं नाम नोङ् धात्वोः इति सूत्रे ऊङ् इत्यस्य ग्रहणार्थं तदुच्चारणं ङकारस्य उच्चारणं तदभावे नाम भवदुक्तरीत्यादि ङकारः नोच्चारित रूपं तु सिद्ध्यते कुरुः इत्यादि किन्तु यवाग्वा इत्यादावपि उदात्त निषेधः स्यात् नोङ् धात्वोः इति सूत्रे अपि ङकारः नास्ति चेत् ऊकारान्त प्रातिपदिकम् इत्युक्ते यवागू ऊकारान्त प्रातिपदिक हेतोः अत्रापि उदात्त निषेधः स्यात् अतएव अत्र भाष्यग्रन्थः एवमस्ति किमर्थो ङकारः विशेषणार्थः क्व विशेषेणेन अर्थः नोङ् धात्वोः नो धात्वोरित्युच्यमाने यवाग्वा इत्यत्रापि प्रसज्जेत सुस्पष्टमत्र अनन्तरं प्रश्नः नो धात्वोः इत्येव अस्तु इदानीं पुनः शङ्का भवतः आक्षेपः कः वर्तते इत्युक्ते नोङ् धात्वोः इत्येतदर्थं तदुच्चारणमिति मास्तु तत्रापि ङकाररहिततया नो धात्वोः इत्येव अस्तु इदानीं यवाग्वा इत्यत्र इदं सूत्रं न प्रवर्तते नोङ् धातोः इति कुतः इत्युक्ते अर्थवद्ग्रहणे नानर्थकस्य इति परिभाषा दोषो वार्यते कथम् अर्थवतः ऊकारात् अर्थवतः धातोश्च पराया शसादिर्विभक्तिः सा न उदात्ता इत्यर्थः यवाग्वा इत्यत्र किं जातम् ऊकारस्य अर्थवत्वं नास्ति अतः तत्र स्वरस्य प्राप्तिः तत्र नास्ति अतः ऊ इत्येव उच्चारितः ङकारः मास्तु इति प्रश्नः समाधानम् उच्यते भोः अर्थवद्ग्रहणे नानर्थकस्य इति परिभाषामाश्रित्य भवद्भिः आक्षेपः कृतः ङकारोच्चारणं मास्तु इति किन्तु सा परिभाषा अत्र न प्रवर्तते कुतः इत्युक्ते तस्याः परिभाषायाः प्रवृत्तौ निमित्तं वर्तते विशिष्टरूपोपादाने एव सा यथा प्रादुहोडोढ्येशैष्येषु
नाम विशिष्य किञ्चित् शब्दस्वरूपं वक्तव्यं यथा ऊह ऊढ ऊढि एष एष्य इत्येवं तादृशे स्थले एव सा परिभाषा प्रवर्तते। वर्णग्रहणे तु न। अतः अत्र नकारः वर्णग्रहणं वर्तते हेतोः अस्याः परिभाषायाः प्रवृत्तिः नास्ति। यदा प्रवृत्तिर्नास्ति गकारस्य उच्चारणं न क्रियते चेत् यवाग्वा इत्यत्रापि ऊकारः वर्तते हेतोः तत्रापि अयं स्वरनिषेधस्य तद्वारणार्थं नकारोच्चारणम् आवश्यकमेव। एवं पुनः प्रश्नः ऊ इति दीर्घोच्चारणं मास्तु। कथं तर्हि नाम ऊतः इति सूत्रम् उ उतः सवर्णदीर्घे सति पदच्छेदः क्रियते उ उतः। इदानीं कुरु उकार तस्मात् उ इत्येव प्रत्ययः स्त्रीप्रत्ययः सवर्णदीर्घे कुरुः इति सिद्ध्यति। इति चेत् सत्यम् उकारद्वयं दीर्घेण निर्दिश्यते। द्वितीयः उकारः बाधकस्य शेषाद्विभाषा इति कपः बाधनार्थः। भवदुक्तं सत्यं यद्यपि अत्र ह्रस्वकारेपि रूपं सिद्ध्यति किन्तु अत्र शेषाद्विभाषा इति सूत्रेण कप् प्रत्ययः प्राप्नोति तद्बाधनार्थं दीर्घोच्चारणम्। अत्र भाष्यं स्पष्टं वर्तते। अथ दीर्घोच्चारणं किमर्थं न उङुतः इत्येव उच्येत। का रूपसिद्धिः ब्रह्मबन्धुः वीरबन्धुः इति सवर्णदीर्घत्वेन सिद्धम् इति आक्षेपः कृतः। दीर्घोच्चारणं किमर्थं मास्तु उङुतः इत्येव उच्यताम्। रूपसिद्धिः ब्रह्मबन्धुः वीरबन्धुः कुरुः इत्यादि कथम् इति चेत् सवर्णदीर्घत्वेन सिद्धम्। एतावता दीर्घोच्चारणं व्यर्थमेव इति प्रश्नः। समाधानम् उच्यते न सिद्ध्यति शेषलक्षणः कप् प्राप्नोति न सिद्ध्यति नाम सवर्णदीर्घः न सिद्ध्यति। कुतः इत्युक्ते अत्र ब्रह्मबन्धु इति शब्दे वा वीरबन्धु इत्यत्र वा कुरु इत्यत्र वा कप् प्रत्ययः प्राप्नोति। तस्य कप् प्रत्ययस्य बाधनार्थं अत्र दीर्घोच्चारणम् अवश्यं कर्तव्यम् अस्ति। एवं स्थिते पुनः प्रश्नः रज्वादिपर्युदासातु वर्णान्तेभ्य एव इति मूलं। रज्वादिपर्युदासात् वर्णान्तेभ्य एव इति मूलं। सूत्रादेव उतः इत्यनुवृत्तौ पर्युदासस्य का आवश्यकता इति। समाधानम् उच्यते उतः इति नानुवर्तते। कुतः दीर्घान्तः अलाबू इति शब्दः भाष्ये दर्शितः। यदि सूत्राद् उतः इत्यनुवर्तते चेत् वार्तिकसुदाहरणं किमुक्तम् अलाबू इत्युक्तम्। अतः पर्युदासेनैव तदर्थलाभः। एवं स्थिते कृकवाकुस्ताम्रचूडः कुक्कुटश्चरणायुधः इति कोशः। कृकवाकुः प्राणिजातिवाचकः ताम्रचूडः कुक्कुटः इत्यर्थः। अतः वार्तिकेन न ऊङ् नाम वार्तिके किं वर्तते अप्राणिजातेश्च इति। कृकवाकुः इत्युक्ते कुक्कुटः प्राणिजातिवाचक इति हेतोः अत्र तु ऊङ् नास्ति। मनुष्यजातित्व अभावेन ऊङ्मुतः इति सूत्रेणापि ऊङ् नास्ति। अतः कृकवाकुः इत्यत्र प्रकृतवार्तिकेन वा नो चेत् ऊङ्मुतः इति सूत्रेण वा उभयथापि ऊङ् प्रत्ययः न प्रवर्तते एव। अनन्तरं पंगोश्च इति सूत्रस्य लघुव्याख्यानम्। अष्टाध्याय्यां चतुर्थाध्यायस्य प्रथमे पादे अष्टषष्टितमं सूत्रमिदं पंगोश्च इति। पंगोः च इति पदविभागः द्विपदं सूत्रमिदं ज्ञाप्रातिपदिकात् स्त्रियां तथा अनुपसर्जनादिति सूत्रत्रयम् अधिक्रियते। ऊङ्त इति सूत्राद् ऊङ् इत्यनुवर्तते। पंगुशब्दात् अनेन सूत्रेण ऊङ् प्रत्ययः क्रियते। नकारस्वरमन्धलोपे सवर्णदीर्घे सति पंगुः इति सिद्ध्यति सुपीर्त्यसृगे च। अत्र वार्तिकं श्वशुरस्युकारकारलोपश्च इति। श्वशुरशब्दात् ऊङ् प्रत्ययः भवति। उकार अकारयोः लोपश्च भवति इति वार्ता। नाम श्वशुर इति प्रातिपदिकम् अनेन वार्तिकेन ऊङ् प्रत्ययः श्वशुर ऊ इति स्थिते
श्वशूर इति प्रातिपदिके यः उकारः वर्तते अन्ते यः अकारश्च वर्तते अनयोर्द्वयोरपि अनेन लोपः विधीयते। तथा च किं जातं श्वशुर इत्यत्र उकारकारलोपे श्व ऋ ऊङ् प्रत्यये योजने श्वश्रू इति भवति। श्वशुरस्य स्त्री श्वश्रूः। वस्तुतः अत्र संयोगादाख्यायन सूत्रेण प्राप्तः ङीष् तदपवादः। श्वश्रूः नाम पतिपत्न्योः प्रसूश्वश्रूः इत्यमरः। पत्युः या माता एवं पत्न्याः या माता सा श्वश्रूः इत्युच्यते। अत्र शेखरकारः पंगोश्च पंगुशब्दो गुणवाचीति पूर्वेण अप्राप्तिः। अत्र ऊङ्गुतः इति सूत्रेण कुतः न भवति इत्युक्ते अत्र जातिवाचकः भवेत् चेदेव तेन सूत्रेण सिद्धिः इति। पंगु इति शब्दस्तु गुणवाचक हेतोः पूर्वसूत्रेण अप्राप्तिः। अनन्तरं श्वशुरस्येति नाम पूर्वमुक्तं श्वशुरस्यकारकारलोपश्च इति तद्वार्तिकम् अनावश्यकम्। कुतः श्वशुरश्वश्रुरा इति एकशेष प्रकरणे सूत्रम्। श्वश्रा इति निर्देशादेव अन्त्य अकारस्य लोपः भवति। अतः ऊकारस्य भवति इति तन्निर्देशसिद्धमेव एतत्। अतएव भाष्ये इदं वचनं न दृश्यते। किं वचनं श्वशुरस्य कारलोपस्य वचनं न दृश्यते एव। ज्ञाप् इति सूत्रं ज्ञाप्रादिकासूत्रस्थ भाष्य स्वरसस्तु अयम् अनूङन्तः अव्युत्पन्नं प्रातिपदिकम्। इतोपि किञ्चित् सूक्ष्मतया पश्यामश्चेत् ज्ञाप्रादिकसूत्रे भाष्ये श्वश्रू इति शब्दः अनूङन्तः ऊङ् प्रत्ययान्तः नास्ति अव्युत्पन्नं प्रातिपदिकं स्पष्टं तत्र उक्तम्। अनन्तरम् अस्य वार्तिकस्य आवश्यकता नास्ति इति। श्वश्रुरा इति निर्देशेन श्वश्रू शब्दः सिद्धः इति ज्ञाप् सूत्रस्थ भाष्यमत्र कथम्। अथ ज्ञाप् ग्रहणं किमर्थं यतोहि भाष्यप्रामाण्यादिति। भाष्ये किं वर्तते इत्युक्ते अथ ज्ञाप् ग्रहणं किमर्थं न प्रातिपदिकादित्येव सिद्धं। ज्ञाप्रातिपदिका सूत्रे ज्ञापिजमास्तु प्रातिपदिका तावदेव भवतु इति चेत् न सिद्ध्यति। नाम ज्ञापग्रहणं विना न सिद्ध्यति। अप्रत्यय इति प्रातिपदिकसंज्ञायाः प्रतिषेधः प्राप्नोति। यद्येष ज्ञापग्रहणे हेतुः त्यूङ् ग्रहणमपि कर्तव्यं। त्यूङ् ति ऊङ् तावपि प्रत्ययौ ति इत्युक्ते योनस्तिः ऊङ् तु प्रकृतसूत्रेण तावपि प्रत्ययौ तिग्रहणे तावत् वार्तं तद्धितः प्रातिपदिकमिति संज्ञा भविष्यति। ऊङ् ग्रहणे चापि वार्तं वर्णान्तात् ऊङ् विधीयते। एकादेशे कृते अन्तादिवद्भावात् प्रातिसंज्ञा भविष्यति। अत्र उद्योतकारः श्वश्रू शब्दः श्वशुरश्वश्रुरा इति निर्देशात् अनूङन्तेव अयम् अव्युत्पन्न इति भावः इति उद्योतकारस्य आशयः। एतावता अस्मिन् पाठे पाककर्ण इत्यादि सूत्रार्थ विचारे अवसरे नित्यस्त्रीलिङ्गेऽपि ङीष् प्रत्यय सिद्ध्यर्थमिदं सूत्रम् इति निरूपितम्। इतो मनुष्यजातिः इति सूत्रव्याख्यावसरे तित्रि शब्दस्य स्त्रियां प्रयोगः समर्थितः। ऊङ्मुतः इति सूत्रविचारावसरे ङकार दीर्घोच्चारणयोः सार्थक्यम्। तत्र प्रसंगात् अर्थवद्ग्रहणपरिभाषायाः वर्णग्रहणे अप्रवृत्तिरिति निरूपितम्। एवं पंगोश्चेति सूत्रव्याख्यावसरे श्वशुरस्यकारकारलोपस्य इति वार्तकस्य अनावश्यकता श्वशुरश्वश्रुरा इति निर्देशेनैव सिद्ध्यति। अनया रीत्या अत्र पाककर्ण इत्यादि सूत्रम् इतो मनुष्यजातिः इति सूत्रम् ऊङ्मुतः इति सूत्रं पंगोश्च इति सूत्रचतुष्टयस्य व्याख्यानं सम्पन्नम्। इत्येतावता अयं पाठः समाप्तः इति शम्।